सिद्धांत मुक्तावली भवतां पाठ्यक्रमः। सिद्धांत मुक्तावली मया पूर्वं प्रोक्तरीत्या कारिकावल्याः व्याख्यानम्, अतः कारिकावली मूलग्रन्थः। कारिकावली सिद्धांत मुक्तावली सहिता प्रकरणग्रन्थविशेषरूपा वर्तते। प्रकरणग्रन्थः नाम प्रवेशग्रन्थः। अस्य दर्शनस्य पारिभाषिकानां शब्दानां विवरणं करोति। दर्शनशास्त्रस्य प्रौढस्य अध्ययनार्थम् आदौ अनायासेन प्रवेशः अपेक्षितः। तदर्थम् अयम् एकः लघुः प्रकरणग्रन्थः। यश आप वीडियो में आओ। आम गुरुजी। तादृशः अयं प्रकरणग्रन्थः। तस्य मूलं तावत् कारिकावली। कारिकावल्याः व्याख्यानमेव सिद्धान्तमुक्तावली। अतः मूलग्रन्थरूपेण विद्यमानकारिकावल्याः कंठस्थीकरणम् अपेक्षितम्। तदर्थमेव अहम् उच्चारणमपि कारितवान्। 5 श्लोकानाम् एकस्मिन् वीडियो मध्ये, अनन्तरं द्वितीय 5 श्लोकानां नाम आहत्य 10 श्लोकानाम् उच्चारणं जातं। तदर्थं वीडियो द्वयं कृतं। तद् वीडियो द्वयं भवतां गणमध्ये स्थापितमपि। तत्र भवन्तः क्रमेण तद् वीडियो द्वयम् आलोक्य उच्चारणस्य अभ्यासं कुर्वन्तु, अनुच्चारणं कुर्वन्तु। स्पष्ट उच्चारणेनैव श्लोकः कण्ठस्थः भवति। स्पष्ट उच्चारणेनैव संस्कारः दृढः भवति। तदानीं वारं वारं स्मरणम् अनायासेन भवति। अतः तदर्थं वीडियो द्वयमस्ति। तदनुसारं भवन्तः अभ्यासं कुर्वन्तु। इदानीम् अहं कारिकावली मूलश्लोकः यो वर्तते तस्य प्रत्येकस्य साधारणं स्थूलम् अर्थं भवत्कृते परिचयार्थम् उपपादयामि। कारिकावल्याः अपि कर्ता विश्वनाथपञ्चाननभट्टाचार्यः एव। मूलग्रन्थमपि एष एव अकरोत्, तस्य व्याख्यानमपि एष एव अकरोत्। मूलग्रन्थे आदौ सः मङ्गलाचरणं करोति। नूतनजलधररुचये गोपवधूटी दुकूलचौराय तस्मै कृष्णाय नमः संसारमहीरुहस्य बीजाय इति। तत्र प्रधानं वाक्यं तस्मै कृष्णाय नमः। कृष्णाय नमः इति प्रधानं वाक्यं। कृष्णाय, श्रीकृष्णाय नमः पृथ्वीभावः नमस्कारः। कृष्णाय नमः नमस्वस्ति स्वाहा स्वधालं वषड्योगाच्च। अतः चतुर्थी विभक्तिः भवति। नमयोगे चतुर्थी, स्वस्ति योगे चतुर्थी, स्वाहा योगे चतुर्थी। अत एव खलु इन्द्राय स्वाहा इति आहुतिः। स्वाहा योगेन चतुर्थी भवति। एवं नमः योगेन चतुर्थी। एवं कृष्णाय नमः। कीदृशाय कृष्णाय नमः इति चेत् तद्वक्ति अत्र तस्मै कृष्णाय नमः। तस्मै सह तौ ते तं तौ तान्, तत्र तस्मै चतुर्थी एकवचनं। कीदृशाय तस्मै
इति चेत् तद्भक्ति गोपवधूटिदुकूलचौराय नूतनजलधररुचये संसारमहीरुहस्य बीजाय। बीजाय कृष्णाय नमः। बीजं नाम कारणं, बीजाय नाम कारणाय। कस्य कृते कारणं? महीरुहस्य कारणं। वृक्षो महीरुहः शाखी। महीरुहो नाम वृक्षः। महीरुहस्य बीजाय नाम वृक्षस्य बीजाय। वृक्षः बीजादेव खलु उद्भवति। वृक्षस्य बीजाय नमः। ओ वृक्षस्य बीजरूपेण अस्ति वा कृष्णः इति चेत् केवलम् एतादृशस्य वृक्षस्य न, संसाराख्यस्य वृक्षस्य। अतः संसार एव महीरुहः, संसारमहीरुहः। संसारमहीरुहस्य बीजाय इत्युक्तम्। संसारः इति चेत् प्रपञ्चः। प्रपञ्चः एव एकः वृक्षः। वयं सर्वेपि प्रपञ्चे वर्तामहे। प्रपञ्चः एव एकः संसारः। प्रपञ्चरूपस्य संसारवृक्षस्य बीजं कारणम् इत्यर्थः। बीजम् इति चेत् सामान्यकारणं नास्ति, आदिकारणम्। यतोहि संसारवृक्षस्य बीजं वयमपि भवामः। अस्माकं गृहपरिवाररूपस्य संसारस्य बीजं वयम् अस्मत्कुलस्य संसाराख्यस्य बीजम् अस्मत्पितृपितामहः प्रपितामहः। परन्तु परिपूर्णस्य प्रपञ्चरूपाख्यस्यैव वृक्षस्य महीरुहस्य बीजं कारणम् आदिकारणम् इति चेत् श्रीकृष्णः। कुतः? सः एव सङ्कल्पं करोति खलु, बहुस्यां प्रजायेयेति सतपोतप्यता सतपस्तप्त्वा तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य इति श्रुतिः अपि तदेव वक्ति। भगवान् सृष्टेः आदिकाले स्वयं बहुभवनसङ्कल्पं करोति। सङ्कल्पं कृत्वा बहु भवति, वृक्षरूपेण संसाररूपेण विस्तृतः भवति इति। अतः यः इच्छति स एव खलु विस्तारं कर्तुं शक्नोति। इच्छा एव नास्ति चेत् कः विस्तारं कर्तुं, सः विस्तारं कर्तुं न शक्नोति। यः इच्छति स एव एकस्याः संस्थायाः विस्तारकः आदिकारणभूतः भवितुमर्हति। यः इच्छति स एव स्वस्य परिवारस्य आदिकारणभूतः विस्तारकः भवितुमर्हति। इच्छत्येव न तर्हि न भवितुमर्हति। एवम् अत्रापि परमपुरुषः स्वयम् इच्छति बहु भवेयम् इति, अतः बहु भवति। संसारस्य प्रपञ्चस्य कारणरूपेण स्वयं भवति। अतः कृष्णाय नमः। कीदृशाय कृष्णाय इति चेत् संसाराख्यस्य वृक्षस्य बीजाय कृष्णाय नमः। संसारस्य प्रपञ्चस्य आदिकारणाय कृष्णाय नमः। पुनः कीदृशः सः कृष्णः? कृष्णः इति शब्दः एव कर्षति इति कृष्णः। कर्षति, आकर्षति सर्वेषां योगिनां, भक्तानां, सामान्यजनानां, प्राणिनां सर्वेषामपि आकर्षणं करोति। नाम तादृशं सौन्दर्यं तस्य, तादृशं चरित्रं तस्य, तादृशं विशिष्टगुणयुक्तत्वं तस्य। अतः सर्वे आकृष्टाः भवन्ति। तादृशाय कृष्णाय नमः। किमर्थम् आकर्षणं तस्य इति चेत् तादृशी कान्तिः अस्ति। यत्र कान्तिः तत्रैव आकर्षणं भवति, अन्यथा तु न भवति। तेजस्वी पुरुषः कश्चित् गच्छति चेत् सर्वे पश्यन्ति, है न?
एकं सौन्दर्यमस्ति चेत् तदानीमेव पश्यन्ति। चार्वाडी मध्ये मार्गे यानेनापि केचन गच्छन्ति, ते किञ्चित् निमेषं स्लो कृत्वा तत्र संस्थाप्य किमिदं भव्यं भवनम् इति दृष्ट्वा आलोक्य गच्छन्ति। किञ्चित् सौन्दर्यमस्ति चेत् खलु पश्यन्ति। एवं श्रीकृष्णे तादृशं सौन्दर्यं, तादृशी कान्तिः। का कान्तिः इति चेत् मेघकान्तिः, नीलमेघकान्तिः, घनश्यामकान्तिः परमपुरुषे श्रीकृष्णे वर्तते। कीदृशं तत् इति चेत् तद्भक्ति नूतनजलधररुचये कृष्णाय। जलधरस्य रुचिः, रुचिः नाम कान्तिः, रुचये कान्तये इत्यर्थः। रुचिरिव रुचिः, कस्य रुचिः इव? जलधरस्य रुचिरिव रुचिः यस्य, सः जलधररुचिः। जलधरः कः? यः जलं धरते सः जलधरः। जलस्य धारणं कः करोति? मेघः करोति। अतः जलधरः नाम मेघः। तदपि जलपूर्णमेघः। जलपूर्णमेघः इति चेत् वर्षाकालीनः मेघः। वर्षाकालीनः मेघः कार्मेघः, कृष्णमेघः, घनरूपेण भवति, कृष्णरूपेण भवति। तादृशस्य घनमेघस्य या रुचिः कान्तिः, तादृशी कान्तिः श्रीकृष्णे वर्तते। अतः सर्वे आकृष्टाः भवन्ति। तदपि यदा कदापि जलं वर्तते तादृशं नास्ति, नूतनजलधरः। इदमिदानीं जलं सम्पूर्णरूपेण पूर्णरूपेण तस्मिन् मेघे वर्तते, तत्तादृशः मेघः। अतः नूतनजलधररुचिः, नूतनजलधररुचये इत्युक्तम्। जलस्य धरः जलधरः, नूतनश्चासौ जलधरः नूतनजलधरः। नूतनजलधरस्य रुचिरिव रुचिः यस्य, रुचिः नाम कान्तिः। नूतनजलधरस्य रुचिः कान्तिः इव कान्तिः यस्य, सः नूतनजलधररुचिः। तस्मै नूतनजलधररुचये। नवीन नीलमेघस्य यादृशी कान्तिः, तादृशी कान्तिः कृष्णे अस्ति। अतः सः कृष्णः आकर्षणशीलः जातः। गगने वर्षा ऋतौ नीलानां मेघानां सञ्चरणं भवति चेत् सर्वे पश्यन्ति। कुतः? नीलमेघस्य कान्तिः एव एकरीत्या अद्भुतरूपेण भवति। मेघे एव एवं दर्शनं चेत् मेघस्य कान्तिरिव कान्तिः यस्य अस्ति तादृशः कृष्णः, तं को वा न पश्यति? सर्वे अपि पश्यन्ति। अतः आकर्षणशीलो भवति श्रीकृष्णः। तादृशाय नूतनजलधररुचये श्रीकृष्णाय नमः। पुनः कीदृशः कृष्णः? अनेकानि लीलाचेष्टितानि करोति सः श्रीकृष्णः। रासक्रीडाम् अकरोत्। गोपवधूटीनां स्नानं यदा अभवत् तदानीं वस्त्रापहरणमपि अकरोत्। गोपी वस्त्रापहरणमपि तत्कृते एका क्रीडा, खेल्, आनन्दः। तद् गोपीतालाब मध्ये द्वारिकायाम् अकरोत्। एतासां स्त्रीणां गोपवधूटीनां स्नानार्थं गतानां वस्त्राणाम् अपहरणमकरोत्। गोपानां वधूट्यः गोपवधूट्यः गोपवधूटीनां दुकूलानि गोपवधूटीदुकूलानि गोपवधूटीदुकूलानां चौरः तस्करः। गुरुजी, वधूटी मतलब क्या होता है? वधूटी गोपी स्त्री इत्यर्थः।
वधू एवं च वधूटी दोनों समान है। गावड़ानु गोपालकोना स्त्री गोपवधूटी। तासां दुकूलानि, दुकूलं नाम वस्त्रं, तद्वस्त्राणाम् अपहरणम् अकरोत्। यावत्पर्यन्तं ते पूर्णसमर्पणपुरस्सरं शरणागतिपुरस्सरं प्रार्थनां न अकुर्वन् तावत्पर्यन्तं भगवान् कृपामेव नाकरोत्। यतोहि जगति तले किमपि नास्ति। द्रौपदी वस्त्रापहरणेपि एवमेव खलु अभूत्। यावत्पर्यन्तं हस्तद्वयमपि पूर्णरूपेण उत्थाप्य सा द्रौपदी हे कृष्णद्वारकावासिन् इत्येवं रूपेण प्रार्थनां न अकरोत् तावत्पर्यन्तं कृष्णः तत्कृते अभयं न अयच्छत्। गोपीवस्त्रापहरणं सामान्यक्रीडनं नास्ति, तत्र तु शरणागतिरहस्यं वर्तते। सर्वेषां शरणागतानां कृते भगवान् रक्षां न यच्छति। पूर्णशरणागतिं यः करोति तत्कृते एव रक्षाभिक्षां प्रयच्छति। पूर्णशरणागतिः इति चेत् स्वसमीपे किमपि न स्थापयेत्, सर्वस्वं समर्पयेत्। दट इज फुल डेडिकेशन, पूर्णत्यागः। पूर्णरूपेण परमपुरुषे शरणागतः नतमस्तकः प्रपन्नः न भवति तर्हि तावत्पर्यन्तं भगवान अपना दर्शन का सुख नहीं देंगे। यहाँ गोपियों के लिए भगवान अपना दर्शन का सुख दिए हैं, क्योंकि गोपियों पूर्ण रूप में अपना सर्वस्व का समर्पण कर चुके, शरणागत हो गए। वो शरणागत का प्रतीक है। क्या ये लोग शरणागत हो सकते हैं, होते हैं, ये समझने के लिए अथवा पूरा प्रपंच को गोपियों का शरणागति को दिखाने के लिए भगवान गोपी वस्त्रापहरण किए। उस गोपी वस्त्रापहरण में गोपवधूटीनां दुकूलानि वस्त्राणि तेषां तासां तेषां वस्त्राणां चौर्यम् अकरोत्। तच्चौर्यमपि तस्य एकं क्रीडनं। तादृशाय गोपी वस्त्रापहरण रूप क्रीडाय कृष्णाय नमः। खेल खेलेंगे तो ही आकर्षण होगा। कोई खेल नहीं दिखाएगा तो उसमें कोई अट्रैक्ट नहीं होंगे। अट्रैक्शन में खेल दिखाना पड़ता है। तो भगवान ने भी खेल दिखाया, तो इसलिए वो अट्रैक्ट हो गए। 16,000 गोपियों उनका अधीन हो गए, समर्पित हो गए, भगवान का शरण में आ गए और भगवान का धाम भी पहुंच गए। तादृशाय गोपवधूटी दुकूल चौराय कृष्णाय नमः। पुनः कीदृशः अयं नूतन जलधर रुचये गोपवधूटी दुकूल चौराय संसारमहीरुहस्य बीजाय तस्मै कृष्णाय नमः। ये अन्वय है। इति आदौ श्रीकृष्णस्य प्रार्थनारूपं मङ्गलाचरणं करोति कः? विश्वनाथपञ्चाननभट्टाचार्यः कारिकावल्याः आदौ।
एतद् मङ्गलाचरणं किमर्थं कर्तव्यम्? एतेन किं प्रयोजनं? कः कुर्यात्? विश्वनाथ पंचानन भट्टाचार्य सः करोति। अत्र मङ्गलाचरणं कः कुर्यात्? किमर्थं कर्तव्यं? कथं कर्तव्यं? तस्य फलं कीदृशं भवति? एतस्य सर्वस्यापि विचारः एतद् मङ्गलपद्यस्य व्याख्यानावसरे स्वयं विश्वनाथपञ्चाननभट्टाचार्यः मुक्तावल्यां चर्चां कृत्वा अनन्तरं निर्णयं करोति। तादृशाय कृष्णाय नमः संसारमहीरुहस्य बीजाय। उसके बाद डायरेक्ट ग्रंथ का आरंभ करते हैं। कथमिति चेत् यथा तर्कसंग्रहे ग्रन्थस्य आरम्भो भवति तद्वदेव। तत्र द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति खलु भवति। तदेव अत्र प्रथमकारिकायाम् उक्तम्, अन्यत् किमपि नास्ति। द्रव्यं गुणस्तथा कर्म सामान्यं सविशेषकम्। समवायस्तथा भावः पदार्थाः सप्तकीर्तिताः। तत्र सप्तैव पदार्थाः, अत्र पदार्थाः सप्तकीर्तिताः इति वदति। किमिति? अनुष्टुप् छन्दसि योजितं। द्रव्यं गुणस्तथा कर्म, द्रव्यगुणकर्म सामान्यं सविशेषकं, सामान्यविशेष समवायाभावाः, समवायस्तथा भावः। इतना ही। इस प्रपंच में, पूरा प्रपंच में 7 पदार्थ है। ये 7 पदार्थों को पूर्ण रूप में समझ लिया तो प्रपंच समझ में आ गया। पूरा 7 प्रपंच को क्यों समझना है? क्योंकि तत्वज्ञानात् मोक्ष प्राप्ति। अपने को हमको समझना है। मैं कौन हूँ ये मुझे समझना है। अहम कः इति मया ज्ञातव्यम्। मया ज्ञातव्यम् अहं कः इति चेत् मत्परितः यद्यदस्ति तदपि ज्ञातव्यं भवति। तदानीमेव एतदहं न, एतदहं न, एतदहं न इति ज्ञातुं शक्नोमि। यावत्पर्यन्तं प्रपंचज्ञानं न भवति तावत्पर्यन्तं स्वात्मज्ञानं न भवति। हम जब तक प्रपंच को समझेंगे नहीं तब तक हम हमें समझ नहीं पाएंगे। इसलिए अपने को समझने के लिए बच्चों को प्रपंच समझना चाहिए। प्रपंच समझाना है, इसलिए बच्चों को स्कूल भेजते हैं, गुरुकुल भेजते हैं। परंतु आजकल गुरुकुल से दौड़ दे के पहले चले जाते हैं, पलायन करते हैं, क्योंकि प्रपंच समझना नहीं है। क्यों प्रपंच समझना? इसलिए अपने को समझना। इसलिए अपने को क्यों समझना? अपने को और प्रपंच को, सबको कोई एक संचालन कर रहा है, उसको समझना है। इसलिए उसको क्यों समझना? इसलिए क्योंकि उसको हमें प्राप्त करना है। उसको क्यों प्राप्त करना? क्योंकि वो अत्यंत उत्कृष्ट फल है। क्योंकि हमें मोक्ष प्राप्त करना है। मोक्ष क्यों करना? क्योंकि धर्म, अर्थ, काम ये सब
सामान्य फल है। इसलिए कैसे सामान्य फल है? अर्थ काम जो है ये दोनों अत्यंत निकृष्ट है। अर्थ काम ये दोनों आदमी को मार देता है, परंतु यावद अपेक्षितम तावत् तो भवेदेव। इसलिए धर्मानुगुण अर्थः धर्मानुगुण कामः, नाम धर्म अविरोधी कामः धर्म अविरोधी अर्थः अपेक्षितः, उससे हानि नहीं होती। धर्म अनुगुण कामः धर्मानुकूल अर्थः एताभ्यां द्वाभ्यां मोक्षः प्राप्यते, परमात्मा का प्राप्ति होगी। परमात्मा का प्राप्ति होना तो परमात्मा को समझना है, नाम आत्म तत्व को समझना है। आत्मतत्व ज्ञानम तदानीमेव भवति यदा अहम स्वात्मानं जानामि। स्वात्मानं तदानीमेव अहम ज्ञातुं प्रभवामि यदा अहम प्रपंचम जानामि। इसलिए परमात्म तत्व ज्ञानार्थम आत्म तत्व ज्ञानम अपेक्षितम, आत्म तत्व ज्ञानार्थम पदार्थ तत्व ज्ञानम अपेक्षितम। इसलिए प्रपंच का सभी पदार्थों को हम समझेंगे तो ये सभी पदार्थों में एक पदार्थ आत्म पदार्थ भी है, उस आत्म पदार्थ में परमात्म पदार्थ भी है। उस परमात्म तत्व को समझेंगे तो जगत कारण को समझ लिया, तो जगत कारण को समझना है तो जगत का कार्य को समझना चाहिए। इसलिए इन्होंने गौतम महर्षि ने प्रपंच को पूरा कौन समझ पाएंगे? बैठे बैठे आप प्रपंच को, प्रपंच में रहने वाला चीज़ों को ग्रुप वाइज कर दो, समझ पाएंगे? जैसा एक ऑफिस में सब इलेक्ट्रॉनिक आइटम्स, सब कंस्ट्रक्शन आइटम्स, सब घर का घरेलू आइटम्स ऐसा विभाग कर लेते हैं। एवं प्रपंचे विद्यमानानां सर्वेषामेव पदार्थानां ज्ञानं गणशः अस्माभिः अवगन्तुं शक्यते। तदर्थमेव पदार्थानां विभागः कृतः। किमिति? द्रव्यं गुणः कर्म सामान्यं विशेषः समवायः अभावः इत्येवं रूपेण इति सप्त एव पदार्थाः। नाम टोटली प्रपंच का सभी पदार्थों को 7 विभाग में बांट लिए, उससे ज़्यादा है ही नहीं। जो भी आएगा तो ये 7 में ही अंतर्गत हो जाएगा। तो एवं रूपेण सप्त पदार्थाः इत्येवं रूपेण यथा तर्कसंग्रहे भणितं तद्वदेव अत्रापि उपपादितं। तत्र तु वाक्यरूपेण अस्ति, अत्र कारिकारूपेण वर्तते। तस्य व्याख्यानं मुक्तावली तत् कथम् इति अग्रिमे वर्गे पश्यामः। परन्तु तत्पूर्वं 5 वा 10 कारिकाणां सामान्यरूपेण मूलार्थम् अधिगम्य अनन्तरं तत् पश्यामः। अतः आपको पहला 10 कारिका वो जो अभी उच्चारण अनुच्चारण करवाया उसका कंठस्थीकरण करके आना। जय गुरु जी। जय श्री स्वामीनारायण। जय श्री स्वामीनारायण। स्वामीनारायण।